वार्तावली दर्शनोत्सुकाः प्रियदर्शकाः विनम्रम् अभिवादनम्। अमरगिरा अलङ्कृताम् इमां वार्तावलीं पञ्चसप्ततितमे अमृताङ्के सज्जीकृत्य उपस्थिताः वयम्। अहमस्मि सुनील जोशी। सत्यप्रिया अहम्। नमस्करोमि सर्वेभ्यः। कथ्यते यन् मानवजीवनं शतवर्षात्मकमस्ति, तत्र चापि पञ्चविंशतिवर्षात्मकाः चतुर्विधक्रमाः भवन्ति। प्रत्येकं च क्रमः ज्ञानविकासस्य सोपानभूतोऽस्ति। सत्यप्रिये, किमिति अध्यात्मप्रवचनम्? नैव नैव, मम कथनं तु इदमेव यत् अस्मदीया वार्तावली अपि विकासस्य ज्ञानप्रसारस्य च अग्रिमपदक्रमाय सन्नद्धास्ति। उचितमिदम्। ज्ञानारम्भस्तावत् सुभाषितेन भवतु। अतिसञ्चयकर्तॄणां वित्तमन्यस्य कारणात् अन्यैः सञ्चीयते यत्नादन्यैश्च मधुपीयते। अनावश्यक जमा किया गया धन ठीक वैसे ही व्यर्थ चला जाता है जैसे मधुमक्खियों द्वारा बड़े परिश्रम से जमा किया गया मधु, जो हमेशा ही दूसरों द्वारा उपभोग किया जाता है। Hoarded money goes waste, like honey gathered by bees so painstakingly, is only enjoyed by others. नूनमेव संचयः लोभमूलोऽस्ति। साम्प्रतिके च काले विमुद्रित मुद्रा विनिमयार्थम् आकुलीभूय इतस्ततः धावद्भिः धनलुब्धैः इदम् अवधेयम्। कीदृशी अस्ति साम्प्रतिकी देशस्थितिः, विविधराष्ट्रेषु च किं किं प्रवर्तते इत्येव जानीमः प्रवाहिवार्ताक्रमे। उत्तरप्रदेशे कानपुरे पुखराया समीपम् इन्दौर पटना द्रुतगामी रेल दुर्घटनायां प्रायेण षट्चत्वारिंशदुत्तरैकशतं जनाः कालग्रासीभूताः, द्विशताधिकाश्च व्रणिताः। रेलविभागेन घटनायाः अन्वीक्षणम् आदिष्टम्। राष्ट्रपति प्रधानमन्त्रिभ्याम् अस्यै घटनायै शोकोभिव्यञ्जितः। संविधान दिन प्रसंगे प्रधानमन्त्रिणा नरेन्द्र मोदिना संविधानस्य अभिनव संस्करणं विमोचितम्। अवसरेऽस्मिन् प्रधानमन्त्री अब्रवीत् यद् विमुद्रीकरण निर्णयः पूर्णसज्जया न विहिता इति कारणेन नैव, अपितु अवैध धनसञ्चायकैः पूर्वसज्जायै समुचितावधिर्न लब्धः इत्यालक्ष्यैव अस्य विरोधो विधीयते। नवदिल्ल्यां सम्पन्ने भाजपा संसदीय दलस्य उपवेशने वित्तमन्त्रिणा अरुण जेटलिना शासनद्वारा विहितं विमुद्रीकरणं प्रोत्साहक पदन्यासत्वेन प्रख्यापितम्। विपक्षिण अभिलक्ष्य वाग्बाण प्रहारं कुर्वता वित्तमन्त्रिणा प्रत्यपादि यत् प्रशासनं विमुद्रीकरणमादाय चर्चायै सज्जम्। पञ्चशत रूप्यकात्मक मुद्रापत्राणां परिचालनावधिरग्रेसारितः। शिलातैलकेन्द्रेषु, रुग्णालयेषु, देयक प्रदान केन्द्रेषु च डिसेम्बर मासस्य पञ्चदशदिनं यावत् एषां मुद्रापत्राणां प्रयोगः शक्यः। राष्ट्रिय राजमार्गेषु वाहनचालनार्थं मार्ग प्रयोग शुल्क मुक्तेरवधिरपि शासनेन डिसेम्बर मासस्य प्रथमदिवसं यावत् अग्रेसारितः। सप्तचत्वारिंशः अन्ताराष्ट्रिय चलचित्र महोत्सवः गोवा राज्ये समारब्धः। ऐषमः चलचित्र महोत्सवोऽयं भारतीय चलचित्रोद्योगे महिलानां योगदानाय समर्पितोऽस्ति। भारतीय चलचित्रवर्गस्य शुभारम्भः इष्टिः इति संस्कृत चलचित्रद्वारा सञ्जातः। गायति हृदयोल्लोलतरङ्गित वारिधिस्तरलमपूर्वः जाने कथं भुवनं सकलं जायेत मधुरमयम्। लोकसभायाः चतुर्णां विधानसभानां च अष्टस्थलानां उपनिर्वाचनेषु सम्मिश्र परिणामाः परिलक्षिताः। संसदीय स्थलेषु असमे, मध्यप्रदेशे च भाजपा दलं, पश्चिम बंगाले च तृणमूल कांग्रेस दलं विजयश्रियमध्यगच्छत्। अरुणाचल विधानसभायां भाजपा दलेन विजयोधिगतः। अनुकूल साफल्ये प्राप्ते सति कार्यकर्तारः प्रधानमन्त्रिणा वर्धापिताः। परमाण् वायुध वहनक्षमं स्वदेश निर्मितं पृथ्वी द्वितीयम् इति प्रक्षेप्यास्त्रम् अल्पावधावेव द्विवारं सफलतया प्रक्षेपितम्। सेनया परीक्षणमिदं ओडिशायाः चान्दीपुर स्थितात् प्रक्षेपणकेन्द्रात् समनुष्ठितम्। आध्यात्मिकगुरुः श्री श्री रविशङ्करः नानादेशेषु शान्तिस्थापनायै विहितयोगदानार्थं डॉक्टर नागेन्द्रसिंह अन्ताराष्ट्रिय शान्तिपुरस्कारेण सभाजितः। पुरस्कारम् उपहरता गृहमन्त्रिणा राजनाथसिंहेन श्री श्री रविशङ्करः मानवतानायकत्वेन, शान्तिदूतत्वेन च प्रख्यापितः।
कवि गायक संगीतकार रूपैः प्रख्यातः कन्नड संगीतकारः गायकश्च एम बालमुरलीकृष्णः अशीति वर्षीय वयसि पञ्चत्वे निलीनः सः वाद्ययन्त्रवादकः सफल पार्श्वगायकश्च अवर्तत। चीनस्य जियांगजी प्रान्ते वैद्युत संयंत्र भवनस्य विध्वंसनेन 67 जनाः मृत्युमुपगताः। क्यूबादेशीयः क्रांतिकारी नेता प्राक्तनस्य राष्ट्रपतिः फिदेल कास्त्रो वयसः 90 वर्षे पञ्चत्वं गतः। अमुना क्यूबा विकासाय आजीवनं प्रयतितम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना फिदेल कास्त्रो मृत्युवे अनुशोचितम्। विराट कोहली स्वीय क्रिकेट जीवने निकष क्रिकेट मानांकन तालिकायां प्रथमवारं चतुर्थ स्थानं प्राप्तवान्। विशाखापत्तन निकष स्पर्धायां प्रथमचक्रे 67.1%, द्वितीयचक्रे च 81 धावनांकानुपार्ज्य असौ इदम् उन्नतपदम् अध्यगच्छत्। संस्कृत भाषा माध्यमेन अपि देश विदेशीय घटनानां वृत्तांकनं संप्रति कियत् सुगमम् अनुभूयते जाने इदमेव संस्कृत भाषायाः विश्वव्यापित्वम्। उचितमेव। अपि जानाति भवति यद् विश्वस्तरे संस्कृत महिमानं गौरवायितुमेव प्रतिष्ठितोऽस्ति विश्व संस्कृत पुरस्कारः। आम् जाने। दर्शकाः गौरवास्पदमेनं पुरस्कारम् अभिलक्ष्य प्रस्तूयते वृत्तमेकम्। भारतीय सांस्कृतिक संबंध परिषदा नवदिल्ल्यां 15-17-2000 विश्व संस्कृत पुरस्कार वितरण समारोह समायोजितः। समारोहोयं नवंबर मासस्य 21 दिनांके समनुष्ठितः। ध्यानास्पदं वर्तते यत् विश्वस्मिन्नपि विश्वे वैदेशिक शोधार्थिभिः संस्कृतक्षेत्रे विधीयमानानां शोधकार्याणां संवर्धनस्य उद्देश्येन 15-17 वर्षे बैंकॉक नगरे समायोजिते 16 विश्व संस्कृत सम्मेलने विदेश व्यवहार मंत्रिणा श्रीमत्या सुषमा स्वराज वर्यया विश्व संस्कृत पुरस्कारस्य घोषणा विहिता आसीत्। अहम् अत्यंत हर्षेण भवतां सर्वेषां सूचनां कर्तुम् इच्छामि यत् भारतीय सांस्कृतिक संबंध परिषद ICCR विश्व संस्कृत पुरस्कारस्य निर्णयम् अकरोत्। अयं पुरस्कारः तेभ्यः विदेशीय विद्वद्भ्यः दास्यते ये संस्कृतभाषायाः क्षेत्रे उल्लेखनीयं योगदानं कृतवन्तः। अस्मिन् अवसरे भारतस्य उपराष्ट्रपतिः डॉक्टर हामिद अंसारी वर्यः विश्व संस्कृत पुरस्कारं व्यतरत्। थाईलैंड देशीया राजकुमारी महाचक्री श्रीन्धोर्न महोदया ऐदं प्राथम्येन 15-17 वर्षीयेण विश्व संस्कृत पारितोषिकेण सभाजिता। It is gracious that the government of India grants me the first World Sanskrit Award. Sanskrit and Thai are very different, but culturally the affinity between Sanskrit or Indian civilization and the Thai cultures is undeniable. अथ च 16-17 अमेरिकीयो भाषाविद् प्रोफेसर जॉर्ज कार्डोना द्वितीय विश्व संस्कृत सम्मानेन बहुमानितः। Think of all these things floating in a sphere in your mind. After all this is memorized and you access it, then you've got an extraordinarily modern concept. अस्मिन् अवसरे उपराष्ट्रपतिना हामिद अंसारिणा उभावपि पुरस्कार भाजनी भूतौ विद्वांसौ वर्धापन वचोभि सभाजितौ। I congratulate Her Royal Highness and Professor Cardona for being the first recipient of ICCR's World Sanskrit Awards. Her Highness is an eminent scholar of Sanskrit and Pali. She is keenly interested in epigraphy and has been a patron of Sanskrit studies in Thailand and propagation of Sanskrit. Professor George Cardona, Professor Emeritus of Linguistics at the University of Pennsylvania, has been singularly responsible for making the University of Pennsylvania a center of Sanskrit learning in North America. कार्यक्रमस्य अनन्तरं महाचक्री श्रीन्धोर्न वर्या राष्ट्रपतिना श्री प्रणव मुखर्जिना साकमपि सम्भाषणं व्यदधात्। निखिलेऽपि विश्वे सर्वतः सर्वथा सर्वतो दृशा च संस्कृतस्य भारतस्य च प्रतिष्ठा पुनरपि संवर्धिष्यते।
छायांकनकारेण लक्ष्मीकांतेन साकम् अहम् युवराज भट्टराई डीडी न्यूज नवदिल्ली। अहो संस्कृत भाषा मधुमधुरा अस्याः च व्याप्तिः मौलिक रचनाभिः सहैव अन्य भाषिक कृतीनां अनुवादेन अपि भूयो भूयः प्रसरति। नूनमेनामेव अनुवाद संकल्पनामनुसृत्य अचिरमेव नयनम् इदं धन्यम् इत्याख्यः कविता संग्रहः एकः लोकार्पितोऽस्ति। अस्य च अनुवादिका राजलक्ष्मी श्रीनिवासन अद्य अस्मदीयम् अतिथिपदं विभूषयति। अन्ताराष्ट्रिय छवि भूषितः माननीयः प्रधानमन्त्री राष्ट्रप्रेम यद्भवन्तः काव्यवल्यां तत् हृष्यामो वयं वर्धापनञ्च कुर्मस्तेषां। पुनश्च डॉक्टर श्रीनिवासन महोदया संस्कृतानुवादं विधाय तदीयस्य काव्यसंग्रहस्य नूतनाम् एकां पृष्ठभूमिं व्यतनोत्। आगच्छन्तु एनामेव पृच्छामि नयनम् इदं धन्यम् इति पुस्तकविषये। नमो नमः महोदये। नमो नमः। तत्र भवत्याः मनसि अस्य पुस्तकस्य संस्कृतानुवादविचारः कुतः समुदितः, कुतश्च भवत्या प्राप्ता एतादृशी प्रेरणा? अहं संस्कृतप्रेमी। सामान्यतः संस्कृतः संस्कृतभाषा क्लिष्टभाषा इति चिन्तनं सर्वेषां मनसि अस्ति एव, परं संस्कृतभाषा अपि अन्यभाषैः इव सरलतया अध्येतुं शक्यते। एतदर्थं हि मया बहु लेखाः बहु कविताः सरलसंस्कृते अनूदिताः। प्रधानमन्त्री नरेन्द्रमोदी महोदयस्य कविताः भावपूर्णाः सन्ति। लेखकस्य लेखनी इव अति तीक्ष्ण आयुधं किञ्चित् नास्ति। भावपूर्णतया नरेन्द्रमोदी महानुभावस्य कवितानि श्रोतॄणां मनसि उत्खादितानि भवति। अत्र मम उद्देश्यं तु फलद्वयप्रापणम् एव, युवानां मनसि सद्भावपूरणकरणं संस्कृतप्रचारणं च, यतः कविताः वचनबद्धाः संस्कृतज्ञानैः अल्पसंस्कृतज्ञानैः अपि ये कविताः अवज्ञातुं शक्यते एवं रसानुभवम् अनुभवितुं शक्यते इति मन्ये। प्रधानमन्त्रिणः कवितानां मुख्यभावः कः, कश्च अंशः भवत्यै अत्यधिकं रोचते? प्रधानमन्त्रिणः कविताः ऐक्यसमये न लिखिताः, भिन्नभिन्नसमये भिन्नभिन्नभावप्रकटने प्रकटनार्थं लिखिताः एव। कवितायाः यः अंशः यः भागः भवत्यै अतितलां रोचते, स भागः कृपया समुदीर्यताम्। अस्माकं प्रकाशप्रदाता सैव अन्नवस्त्रसंस्काराः सुलभ्याः, अन्नवस्त्रसंस्काराः सुलभ्याः, भूमिरियम् अनवरतम् आर्द्रायेव भरिताकाशम् इव, ऐक्यम् समत्वम् आत्मसन्तुष्टिरिति, ऐक्यम् समत्वम् आत्मसन्तुष्टिरिति, अस्माकं देशं तेजोयुक्तं कुर्मः, अस्माकं देशं तेजोयुक्तं कुर्मः, तदेव अस्माकं प्रभूतप्रकाशं प्रदद्याते, तदेव अस्माकं प्रभूतप्रकाशं प्रदद्याते। हार्दाः धन्यवादाः महोदये। तत्र डीडी न्यूज़ पक्षतः अपि मम पक्षतः अपि नमांसि भूयांसि। धन्यवादः।
बालानां सुखबोधाय अनुवादो वयं विहितः इति प्रतिपादितं अतिथिवर्यया। एवमेव संस्कृतस्य सुखबोधाय एव अस्माभिरपि प्रवर्त्यते सरल संस्कृत शिक्षणं। नमस्कारः। अद्य पुनः वार्तावल्याः संस्कृत शिक्षण कक्षायां भवतां भवतीनां च हार्दं स्वागतम्। आदौ पुनरभ्यासः। एषः अरुणकिशोरः पठतु। स्वयमेव संस्कृत शिक्षणम्। अरुणकिशोरः पठति। अरुणकिशोरः किं करोति? अरुणकिशोरः पठति। भवान् अत्र आगच्छतु। मिष्टान्नम्, एतत् मिष्टान्नं खादतु। नन्दरामः किं करोति? मिष्टान्नं खादति। नन्दरामः मिष्टान्नं खादति। बहु शोभनम्। अधुना भूतकालिकी क्रियायाः प्रयोगः। नन्दरामः मिष्टान्नम् अखादत्। अरुणकिशोरः पुस्तकम् अपठत्। अरुणकिशोरः किम् अकरोत्? अरुणकिशोरः पुस्तकम् अपठत्। बहु शोभनं। गच्छतु। अहं वार्तावलीं पश्यामि। गतशनिवासरे अहं वार्तावलीम् अपश्यम्। वयं वार्तावलीं पश्यामः। गतशनिवासरे वयं वार्तावलीम् अपश्याम। सरलदृष्ट्या अहं वार्तावलीं दृष्टवान्। अहं विगतशनिवासरे वार्तावलीं दृष्टवान्। एषा कविता। एषा कविता। कविता शनिवासरे वार्तावलीं दृष्टवती। वार्तावलीं दृष्टवती। यथा भवान् भवति तथैव दृष्टवान् भवति। यथा भवान् भवति तथैव दृष्टवान् भवति। एषः मृत्युञ्जयः। एषः मृत्युञ्जयः। मृत्युञ्जयः श्लोकं वदति। या गुन्देन्दु तुषारः। एषः श्लोकं वदति। मृत्युञ्जयः श्लोकम् अवदत्। कः श्लोकम् अवदत्? मृत्युञ्जयः श्लोकम् अवदत्। मृत्युञ्जयः श्लोकम् अवदत्। मृत्युञ्जयः श्लोकम् उक्तवान्। मृत्युञ्जयः श्लोकम् उक्तवान्। बहु शुभं। भवती अत्र आगच्छतु। एषा लिखति। एषा लिखति। एषा सोनी। एषा सोनी। सोनी लिखितवती। लिखितवती लिखितवान्। गतवान् गतवती। लिखितवान् लिखितवती। उक्तवान् उक्तवती। पठितवान् पठितवती। एवमेव बहुवचने। भवान् भवन्तः। भवन्तः किं कुर्वन्ति? वयं पठामः। वयं पठामः। भवन्तः एवमेव लिखितवन्तः। विगतशनिवासरे भवन्तः वार्तावलीं दृष्टवन्तः। विगतशनिवासरे भवत्यः वार्तावलीं दृष्टवत्यः। किं कुर्वत्यः? दृष्टवत्यः। बहु शोभनम्। भवान् अत्र आगच्छतु। एषः सूर्यप्रकाशः। एषः सूर्यप्रकाशः। हसतु। सूर्यप्रकाशः हसितवान्। सूर्यप्रकाशः हसितवान्। साम्प्रतं यथा लिखितवान् लिखितवती। पठितवान् पठितवती। चलितवान् चलितवती। एवमेव योजयित्वा भवन्तः वदन्तु। अहं पठामि। अहं पठितवान्। अहं पठामि। अहं पठितवान्। अहं पश्यामि। अहं पश्यामि। अहं दृष्टवान्। अहं दृष्टवान्। वयं पठामः। वयं पठितवन्तः। वयं पठितवन्तः। वयं लिखामः। वयं लिखितवन्तः। एवमेव स्त्रीलिङ्गे। अहं पठामि। अहं पठितवती। अहं पठितवती। अहं लिखामि। अहं लिखितवती। अहं लिखितवती। अहं हसामि। अहं हसितवती। वयं पठामः। वयं पठितवत्यः। वयं पठितु। वयं लिखामः। वयं लिखितवत्यः। वयं हसामः। वयं हसितवत्यः। वयं हसितवत्यः। बहु शोभनं। समीचीनं। साम्प्रतम् एकं गीतम्। असृजन् कवयः दिव्यम्। असृजन् कवयः दिव्यम्। संस्कृतामृतम्। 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 अपश्यन् ऋषयः मन्त्रान्। अपश्यन् ऋषयः मन्त्रान्।
वेदवाङ्मयं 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 वाल्मीकिरलिखत् काव्यं वाल्मीकिरलिखत् काव्यं रामायणं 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 व्यासश्चारचयद्ग्रन्थं व्यासश्चारचयद्ग्रन्थं महाभारतं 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 रचितवान् कालिदासः रचितवान् कालिदासः अभिज्ञानशाकुन्तलम् अभिज्ञानशाकुन्तलम् लिखितवान् आर्यभट्टः लिखितवान् आर्यभट्टः प्रथमं गणितशास्त्रं प्रथमं गणितशास्त्रं सृष्टवान् भरद्वाजः सृष्टवान् भरद्वाजः पूर्वं विमानशास्त्रं पूर्वं विमानशास्त्रं रचितवान् पाणिनिश्चः रचितवान् पाणिनिश्चः व्याकरणसूत्रशास्त्रं व्याकरणसूत्रशास्त्रं असृजन् कवयः दिव्यं असृजन् कवयः दिव्यं संस्कृतामृतं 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 अपश्यन् ऋषयः मन्त्रान् अपश्यन् ऋषयः मन्त्रान् वेदवाङ्मयं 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 असृजन् कवयः दिव्यम् असृजन् कवयः दिव्यम् संस्कृतामृतं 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 साम्प्रतं सम्पन्ना इयं कक्षा आगामि सप्ताहे पुनरागमिष्यामः तावत्पर्यन्तं नमस्कारः दर्शकाः वार्तावल्याः विशेषोऽयम् अङ्कः कतिचित् कालपूर्वं ह्रासोन्मुखीं संस्कृतभाषां पुनरेकदा अमृतभाषात्वेन प्रतिष्ठापयितुं पदे पदे कृतश्रमोऽस्ति अस्याः एव भाषायाः प्रचाराय प्रोत्साहनाय च कल्पते अस्मदीया गीतानुवादस्पर्धा हम लाए हैं तूफान से किश्ती निकाल के इस देश को रखना मेरे बच्चों संभाल के अद्य चास्ति निर्णय घोषणा दिवसः तर्हि भवताम् उत्कंठा प्रशाम्यते अधुना हम लाए हैं तूफान से किश्ती निकाल के इति गीतस्य अनुवाद कर्तृषु विजेता अस्ति नवदिल्लीतः चुंडी वेंकट शेषगिरी रावः वयमानयाम नावं झञ्झावातात् बहिः देशम् इमं करोतु बालकाः रक्षितम् वयमानयाम नावं झञ्झावातात् बहिः देशम् इमं करोतु बालकाः रक्षितम् यूयं विशाल भारतस्य भावि भविष्यम् देशम् इमं करोतु बालकाः रक्षितम् वयमानयाम नावं झञ्झावातात् बहिः देशम् इमं करोतु बालकाः रक्षितम् परिपश्यत नष्टं न भवेत् उपवनम् इदम् परिपश्यत नष्टं न भवेत् उपवनम् इदम् प्रियबापुना संसेचितं रुधिरेण नन्विदम् संरक्षणिमं दीपकं ननुहुतात्मना देशं इमं करोतु बालकाः रक्षितम् वयमानयाम नावं झञ्झावातात् बहिः देशम् इमं करोतु बालकाः रक्षितम् महोदय वर्धापनानि सन्तु सम्प्रति च नूतनं स्पर्धागीतम् सुनील अस्मदीया संस्कृतभाषा तु श्रवणमात्रेणैव माधुर्यं प्रकटयति यत्र च माधुर्यं विलसति तत्रैव स्नेहानुरागः राजते अयम् अनुरागश्चैव पुनः गीतरूपतामेति ईदृशं चैवास्तीदं नूतनं स्पर्धागीतम् Thank you.
का नगमा है, मौजों की रवानी है, एक प्यार का नगमा है, मौजों की रवानी है, जिंदगी और कुछ भी नहीं, तेरी मेरी कहानी है। दर्शकाः, दिसंबर मासस्य पंचम दिवसोस्ति अस्य गीतस्य गीतानुकूल मौलिकानुवाद प्रेषणाय अंतिमः अवधिः। तदनु दशमे दिनांके स्पर्धा निर्णयः घोषयिष्यते। सत्यप्रिये, अस्मदीय वार्तावली विषये दर्शकानां प्रतिक्रियाः वैविध्यं भजन्ते। अस्मदीयः अन्यतम दर्शकः आशीष त्यागी सूचयति, वार्तावली कार्यक्रमः मह्यं अतितराम रोचते। कार्यक्रमोयं पुरातन स्मृति संजीवकः इवानुभूयते मया। वार्तावल्याः नियमित दर्शकः संस्कृत प्रचार प्रसार निरतः च जगदीश डाभी वार्तावल्याः गुणगान पूर्वकं लिखति यत् कार्यक्रमोयं अनुदिनं नवताम् आधत्ते, संस्कृतं जनभाषात्वेन प्रतिष्ठापयितुं अयं कार्यक्रमः भूयो भूयः वृद्धिमेतु। दर्शकाः, संस्कृत समुपासनायै समर्पित वार्तावल्याः एषः अङ्कः अन्यदपि एकम् अभिनवरूपम् आवहति। संगीतमपि अस्यां भाषायां सारल्येन समाहितम्। अमुमेव नृत्य संगीतानन्दम् अनुभवन्तु भवन्तः। अनुज्ञापयन्तु चास्मान्। जयतु संस्कृतं, जयतु भारतम्। जय जगदीश हरे हरे, जय जगदीश हरे, जय जगदीश हरे हरे, जय जगदीश हरे। क्षितिरति विपुलतरे तव तिष्ठति पृष्ठे, धरणि धरण किण चक्र गरिष्ठे, केशव धृत कच्छप रूपा।